Yes. आरम्भ। श्री शंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय गुरुवे कमपि प्रबन्धम्। तत्र ह्यः अन्ते निरस्तातिशून्यात्मकत्वात् इत्यस्य अर्थद्वयं वर्तते। तत्र एकः अर्थः उक्तः आसीत्, इतः परं तदग्रे विषयः गच्छति। ततः प्राक् किञ्चित् तत् पुनः स्मारयामि। निरस्तातिशून्यात्मकत्वात् तत्र शून्यता नास्ति। सुषुप्त्यवस्थायां यदि किमपि नास्ति इत्युच्यते, सर्वव्यवहारः उच्यते, तर्हि अतिशून्यात्मकता स्यात् खलु इति चेत् न। तत्र निरस्तातिशून्यात्मकत्वात् तत्र अतिशून्यता नास्ति। कुतः? चैतन्यं तत्र किञ्चित् सुषुप्तिसाधकत्वेन वर्तते। यदि तत्र सर्वशून्यता उच्यते, तर्हि ततः पुनः उत्थान अनुपपत्तेश्च तत्काले सर्वशून्यता नास्ति इति एकं समाधानम् उक्तम्। एकः अर्थः उक्तः। तत्र प्रागेव न खम् इत्यादिना शून्यवादः निराकृतः अस्ति इति कृत्वा पुनः तन्निराकरणाय अयं प्रसङ्गः न आदर्तव्यः, अपि तु अन्यः अर्थः एव तत्र वक्तव्यः इति द्वितीयः क्रमः इदानीम् उच्यते। यद्वा निरस्तम् अशनायातीतम् अद्वितीयम् अतिशून्यं यत् ब्रह्म तदात्मकत्वात् इति। निरस्तम् इति शब्देन अशनायाद्यतीतम् इति अर्थः उच्यते। अशनापिपासे शोकमोहौ जरामृत्यु इत्यादिकं सर्वमपि तस्य निरस्तम् अस्ति इति अर्थः निरस्तम् इति शब्देन उच्यते। तथा च निरस्तम् अतिशून्यं नाम द्वितीयशून्यम् इत्यर्थः। एतदपेक्षया द्वितीयं किञ्चित् नास्ति इति अतिशून्यशब्देन उच्यते। तेन च एतदपेक्षया द्वितीयं किञ्चित् नास्ति इत्यनेन किं सिद्धम्? अद्वितीयम् इति अर्थः सिद्ध्यति। तर्हि अद्वितीयम् अतिशून्यं यत् ब्रह्म तदात्मकत्वात् जीवस्य नाम जीवात्मनः सुषुप्त्यवस्थायां केवलम् अद्वितीय ब्रह्मात्मकत्वं वर्तते इति अत्र बोध्यते। निरस्तातिशून्यात्मकत्वात् अहं केवलः शिवः तत्र अद्वितीयः अवशिष्टः अस्मि इति अर्थः तत्र विवक्षितः अस्ति। पंक्तिं पठामि। यद्वा निरस्तम् अशनायाद्यतीतम् अद्वितीयम् अतिशून्यं यद् ब्रह्म तदात्मकत्वात् इत्यर्थः। तदात्मकत्वात् जीवात्मनः सुषुप्त्यवस्थायां केवलम् अद्वितीय ब्रह्मात्मकत्वं भवति इति अर्थः सिद्धो भवति। एतस्मिन् अर्थे तत्र श्रुतिः उदाह्रियते। यदा वै पुरुषः स्वपिति नाम सदा सौम्य तदा संपन्नो भवति तत्र तथा तथा तद्यथा प्रेया स्त्रिया संपरिष्वक्तः न बाह्यं किंचन वेद नान्तरम् एवमेव अयं पुरुषः प्रज्ञानेन आत्मना संपरिष्वक्तः न बाह्यं किंचन वेद नान्तरम् इति। तर्हि यत्र यदा वै पुरुषः सुषुप्त्यवस्थायां पुरुषः स्वपिति नाम भवति, नाम लोके यदा सः स्वपिति इति कथ्यते, सुषुप्तिं गतः इति कथ्यते, तदा सः सदा संपन्नो भवति। सौम्य तदा सः आत्मा सदा संपन्नो भवति। तत्र उदाहरणं दीयते। यथा प्रेया कश्चित् पुमान् प्रेया संपरिष्वक्तः सन् बाह्यं किंचन न वेद नान्तरं न किंचित् वेद केवलं तदात्मकः तिष्ठति, तद्वत् सुषुप्तिं गतः प्राज्ञेन आत्मना संपरिष्वक्तः ब्रह्मणा संपरिष्वक्तः एकीभूतः न बाह्यं किंचन जानाति नान्तरम् अन्यत् किंचित् न जानाति इति अर्थः तत्र विवक्षितः अस्ति। एवं तेन उपसंहारः क्रियते। तेन जगत्कारणीभूत सर्वज्ञ सर्वशक्ति परिपूर्णानंद बोध रूपेण ब्रह्मणा सह एकत्वात् असंसारी एव जीवः इति सिद्धम्। अयं श्लोकः इदानीम् आरम्भतः अयं विचारः कुतः आरब्धः आसीत्? तत्त्वमसि इत्यत्र त्वं शब्दार्थः कः इति विचारः आरब्धः आसीत्। त्वं शब्दस्य लक्ष्यार्थः कः इति। तर्हि तदत्र अन्ते समाह्रियते किमिति?
जगत्कारणीभूत सर्वज्ञ सर्वशक्ति परिपूर्ण आनंदबोध रूपेण ब्रह्मणा सह एकत्वात् असंसारी एव जीवः स एव तद्रूपेण ब्रह्मरूपेण अत्र त्वंपदलक्ष्यार्थो भवति इति सिद्धम् इति त्रिभिः श्लोकैः त्वंपदस्य कः अर्थः त्वंपदस्य वाच्यार्थः कः त्वंपदस्य लक्ष्यार्थश्च कः इति निरूपणं कृतम् इतः परं ग्रन्थप्रबन्धेन किं क्रियते इति चेत् तत्पदार्थस्य कोऽर्थः इति विचारः प्रस्तूयते तदेव प्रतिज्ञाय अग्रे निरूपणं कुर्वन्ति इतः परं तावत् आदौ किं भवति इदानीम् अग्रिमः यः श्लोकः वर्तते न साङ्ख्यम् इत्यादि तेन अन्येषां दार्शनिकानां मते तत्पदार्थः कः इति तत्पदार्थत्वेन यदुच्यते तस्य निराकरणं क्रियते तर्हि आदौ तावत् ग्रन्थकर्तृभिः ते पक्षाः अत्र निरूप्यन्ते तत ऊर्ध्वं श्लोकेन तस्य निराकरणं क्रियते इति क्रमः इतः परं वर्तते पंक्तिं पठामि एवं तावत् त्रिभिः श्लोकैः वादिविप्रतिपत्ति निराकरण पूर्वकं त्वं पदार्थः निर्धारितः तत्र वादिभिः ये आक्षेपाः कृताः अथवा ये प्रश्नाः तत्र प्रसक्ताः तेषां सर्वेषामपि निराकरणपुरस्सरं त्वं पदार्थः निर्धारितः त्वं पदस्य वाच्यार्थः कः लक्ष्यार्थश्च कः इति तत्र निर्णयः कृतः सम्प्रति तत्पदार्थः तथैव निर्धारणीयः वादि विप्रतिपत्ति निराकरण पूर्वकं निर्धारणीयः वर्तते अतः तत्र निराकार्याः वादि विप्रतिपत्तयः प्रदर्श्यन्ते इतः परं वादि विप्रतिपत्तयः तत्र काः भवन्ति इति उपपाद्यते इत्याशयः आदौ तावत् प्रतिज्ञा क्रियते वेदान्त सिद्धान्तः कः इति तत ऊर्ध्वं तदुपरि आक्षेपाः प्रस्तूयन्ते ननु न ब्रह्मणा सह जीवस्य ऐक्यम् उपपद्यते इदम् अयं प्रधानः प्रश्नः किमिति ब्रह्मणा सह जीवस्य ऐक्यं नोपपद्यते ऐक्यम् उपपद्यते इति वेदान्त सिद्धान्तः नोपपद्यते यतः अयमयं सिद्धान्तः अस्ति इति अन्ये दार्शनिकाः इति क्रमः ननु न ब्रह्मणा सह जीवस्य ऐक्यम् उपपद्यते तथा हि इति तस्यैव निरूपणम् आरभ्यते सच्छब्दवाच्यं जगत्कारणं ब्रह्म सदैव सौम्येदमग्र आसीत् इत्यादि वाक्येन प्रतिपादितम् इति वेदान्त सिद्धान्तः किमिति सदैव सौम्येदमग्र आसीत् तत्र उदाहरणार्थं कदाचित् अपराह्णे अहं मृदं दृष्ट्वा सायंकाले गच्छामि तत्र घटं पश्यामि तो योऽयं घटः सः प्राक् मृदासीत् इति यदा वदामि तदा कः आशयः विवक्षितः वर्तते अयं घटः प्राक् मृदेव आसीत् कारणरूपेण आसीत् मृद्रूपेण आसीत् इति विवक्षा तत्र यथा वर्तते मृतः तत्र घटं प्रति कारणत्वं यथा तत्र विवक्षितमस्ति तद्वत् सदैव सौम्येदमग्र आसीत् इदं यद् नामरूपाभ्यां व्याकृतं प्रकृते वर्तते तत् सर्वमपि प्राक् सदैव आसीत् तद्रूपेण आसीत् इति तत्र ततः कारणत्वं जगत्कारणत्वं तत्र विवक्षितमस्ति तर्हि अनेन वाक्येन जगत्कारणं ब्रह्म प्रतिपाद्यते परन्तु तत्र एतेन वाक्येन जगत्कारणं ब्रह्म न प्रतिपाद्यते अपि तु जगत्कारणं किञ्चित् अन्यदेव प्रतिपाद्यते इति अन्ये दार्शनिकाः मतीयाश्च इतः परं तेषां निरूपणं क्रियते जगत्कारणञ्च प्रधानम् अचेतनमिति साङ्ख्याः सदे तत्र जगतः कारणं प्रधानम् अचेतनं तच्च अचेतनं तेषां मते प्रधानं प्रकृतिः अव्यक्तम् इति यः पदार्थः उच्यते सः प्रधानम् इति यद् वर्तते तदेव जगतः कारणं तच्च प्रधानं त्रिगुणात्मकं सत्त्वरजस्तमो गुणात्मकं वर्तते तस्मिन् प्रधाने सत्त्वरजस्तमो गुणानां साम्यता समानता वर्तते साम्यता इति न भवति साम्यं वर्तते यदा तेषु उच्चावचता भवति उच्चावचं तद्यदा भवति तदा तत्र जगतः सृष्टिः भवति इति तेषां सिद्धान्तो वर्तते अत्र सच्छब्देन सत्त्वगुणाश्रयः प्रधानमेव एतैः स्वीक्रियते इति कृत्वा जगत्कारणं प्रधानम् अचेतनम् इति साङ्ख्याः कथयन्ति तत्र अग्रे पाशुपताः
केचित् पाशुपतदर्शनम् इति किञ्चित् वर्तते। ते किं वदन्ति इति चेत् पशुपतिः इति यः वर्तते स एव ब्रह्मशब्दवाच्यः, स एव ईश्वरः ब्रह्म च, तदेव तत्र जगत्कारणम् इति इमे वदन्ति। किमिति? पशुपतिरेव जगत्कारणम् इति वदन्ति। अस्य उपासकः जीवः भवति। यद्यपि पशुपतिरपि चेतनः, जीवोऽपि चेतनः, परन्तु जीवः यः वर्तते सः पशुपतेः उपासको वर्तते। उपास्य उपासकयोः अवश्यं भेदः भवतीति कृत्वा पशुपतिः जगत्कारणं, जीवः तदुपास्यः इति कृत्वा अयं ततः भिन्नः एव इति जीवब्रह्मणोः अभेदः एतैरपि नाङ्गीक्रियते। पूर्वं सांख्यमते तावत् तैः ब्रह्म इति पदार्थः एव नाङ्गीक्रियते इति कृत्वा तन्मते तु जीवब्रह्मणोः अभेदः नैव प्रसक्तः। एतन्मते पशुपतिरेव ब्रह्म इति एतैः उच्यते, परन्तु अयं जीवात् भिन्नः एव इति अङ्गीक्रियते। यतः अयं पशुपतिः जीवस्य उपास्यः, अतः उपास्य उपासकयोः भेदात् तयोर्मध्ये भेदो वर्तते इति एतेषां सिद्धान्तः। पङ्क्तिं पठामि। पशुपतिरेव जगत्कारणं स च चेतनोऽपि जीवात् भिन्नः तदुपास्यः एव इति पाशुपताः। इतः परं भागवतं परमप्रमाणत्वेन मन्वानाः ये पाञ्चरात्रिकाः वैष्णवाः तेषां पक्षः निरूप्यते। तेषां मते भगवान् वासुदेवः एव ब्रह्मस्थानीयः, ईश्वरः जगत्कारणम् इति उच्यते। तैः वासुदेवः एव ईश्वरः, स एव च जगत्कारणम् इति उच्यते। परन्तु तस्मात् तैः तस्मात् ईश्वरात् वासुदेवात् संकर्षणाख्यः जीवः उत्पद्यते इति उच्यते। तस्मात् वासुदेवात् संकर्षणाख्यः जीवः, अयं प्रथमः जीवः सर्वजीवाभिमानी इति तैरुच्यते। तर्हि तस्मात् संकर्षणाख्यः जीवः उत्पद्यते। पुनः तस्मात् संकर्षणात् प्रद्युम्नः अयं च मनः इत्युच्यते। किमिति? सर्वेषां जीवानां मनोभिमानी, मनसः अभिमानी प्रद्युम्नः इति अयम् उत्पद्यते। तस्माच्च अहङ्कारः स च अनिरुद्धः इत्युच्यते। अयं च सर्वेषां जीवानाम् अहङ्काराभिमानी इति किं त्रयाणाम् उत्पत्तिः वासुदेवात् उच्यते। वासुदेवात् संकर्षणाख्यः जीवः, मनः प्रद्युम्नः, अहङ्कारः अनिरुद्धः इति एतेषां त्रयाणाम् उत्पत्तिः उच्यते। अत्र च जीवस्थानीयः संकर्षणाख्यः यः वर्तते सः वासुदेवात् उत्पन्नः इति कृत्वा कार्यरूपः, वासुदेवस्तु कारणरूपः, अतः कार्यकारणयोः अवश्यं भेदो वर्तते इति कृत्वा एतैः कार्यकारणयोः भेदाभ्युपगमात् वासुदेवात् जीवः भिन्नः एव इति एतैः उच्यते। पश्यन्तु, पङ्क्तिं पठामि। भगवान् वासुदेवः ईश्वरः जगत्कारणं, तस्मात् उत्पद्यते संकर्षणाख्यः जीवः, तस्मात् मनः प्रद्युम्नः, ततः अहङ्कारः अनिरुद्धः। तेन कार्यत्वात् जीवस्य, यतः वासुदेवात् संकर्षणाख्यः जीवः उत्पद्यते, तस्मात् कार्यत्वात् जीवस्य तेन सह न ब्रह्मणः वासुदेवस्य, ब्रह्मस्थानीयः अत्र वासुदेवः, ततः न ब्रह्मणः वासुदेवस्य अत्यन्ताभेदः उपपद्यते, अत्यन्ताभेदः न उपपद्यते इति एतेषां सिद्धान्तः। इमे पाञ्चरात्रिकाः वैष्णवाः भागवतं परमप्रमाणत्वेन मन्यन्ते। तत्रापि अपरः विशेषो नाम वासुदेवे एतैः षड्गुणाः उच्यन्ते। एते षड्गुणाः निरतिशयाः वासुदेवे वर्तन्ते। ते च ज्ञानं, बलं, वीर्यम्, ऐश्वर्यं, शक्तिः, तेजः इति षड्गुणाः एतैः तत्र वासुदेवे उच्यन्ते। एते च वासुदेवे एव भवितुमर्हन्ति। यद्यपि एतत् कार्यरूपेषु संकर्षण प्रद्युम्न अनिरुद्धेषु इमे गुणाः सन्ति, परन्तु एतेषां सर्वेषामपि किम् उच्चता तत्र न भवति। केवलं तत्र केषाञ्चित् गुणानां तिरोभावः तत्र भवति इति एतेषां सिद्धान्तो वर्तते। तर्हि वासुदेवाख्यः ईश्वरः जगत्कारणं,
तत् कार्यरूपः जीवः इति कृत्वा तदपेक्षया अयं भिन्नः एव इति एतेषां सिद्धान्तो वर्तते। इतः परं जैनानां त्रिदण्डिनां च सिद्धान्तः उच्यते। तत्र यद्यपि जैनाः त्रिदण्डिनाश्च ये वर्तन्ते तेषां परस्परं महान् भेदो वर्तते। तत्र जैनाः नास्तिकाः वेदं प्रमाणत्वेन न मन्यन्ते, त्रिदण्डिनः वैष्णवाः ते वेदं प्रमाणत्वेन मन्यन्ते, परन्तु अस्मिन् विषये ईश्वरविषये एतेषां मतसाम्यम् अस्ति इति कृत्वा उभयोः एकदा एव निरूपणम् अत्र कृतमस्ति। परिणामी नित्यः सर्वज्ञः भिन्नाभिन्नः इति। ईश्वरः यः वर्तते आदौ तावत् जीवस्वरूपं किमिति पश्यामः। जैनमते जीवात्मा यः वर्तते सः शरीरपरिमाणः परिणामी वर्तते। एवमेव ईश्वरः अपि परिणामी एव। सः यथा कामम् अणुः महान् इत्यादि रूपेण परिणमितुं समर्थो वर्तते, परन्तु तथापि प्रवाहनित्यता तस्मिन् वर्तते इति एतेषां सिद्धान्तो वर्तते। वेदान्तिनः तावत् आत्मनः ब्रह्मणः कूटस्थनित्यत्वम् उच्यते, परन्तु एतैस्तावत् ईश्वरस्य किं प्रवाहनित्यता उच्यते। प्रवाहवन्नित्यता न कूटवन्नित्यता इति एतेषां मतभेदो वर्तते। अयं सर्वज्ञः इति च एतैः अङ्गीक्रियते। तत्र जीवेश्वरयोः भेदाभेदः एतैः उच्यते। जीवस्य ईश्वरस्य च स्वरूपेण भेदः अस्त्येव। यतः जीवः अल्पज्ञः, ईश्वरः सर्वज्ञः, अतः तयोः स्वरूपेण भेदस्तु अस्त्येव, परन्तु चैतन्यात्मना चेतनात्मना तु एतयोः अभेदः इति एतेषां भेदाभेदवादो वर्तते। नाम भेदोऽपि सत्यः अभेदोऽपि सत्यः इति। तत्र अस्माभिरपि तत्त्वमसि इत्यत्र यदा वाच्यार्थयोः निरूपणं कुर्मः तदा तत्र जीवेश्वरयोः भेदः अस्माभिरपि उच्यते, परन्तु सः उपाधिकृतः भेदः अस्माभिः उच्यते, न उपाधि निरपेक्षः। तत्र उपाध्यभावे तु तयोरभेदः एव स एव सत्यः इति अस्माकं सिद्धान्तः। एतेषां तु मते भेदोऽपि सत्यः अभेदोऽपि सत्यः इति एतेषां सिद्धान्तो वर्तते। पंक्तिं पठामि। परिणामी नित्यः सर्वज्ञः भिन्नाभिन्नः इति जैनाः त्रिदण्डिनश्च, त्रिदण्डिनः इत्यनेन वैष्णवाः केचित् उच्यन्ते। इतः परं मीमांसकसिद्धान्तः पूर्वमीमांसकानां सिद्धान्तः उच्यते, भट्टानां प्राभाकराणां च। नास्ति सर्वज्ञत्वाद्युपेदं ब्रह्म। एतैः ब्रह्म इति किञ्चित् जगत्कारणं सर्वज्ञं वर्तते इति नाङ्गीक्रियते। तत्र जीवः एव स्वकर्मवशात् शुभाशुभं फलं प्राप्तुं समर्थो वर्तते, अतः तत्र जगत्कारणत्वेन सर्वज्ञः कश्चित् अपेक्षते इति नास्ति, अतः ब्रह्मणः अपेक्षा नास्ति इति कृत्वा ब्रह्म इति पदार्थः एव नास्ति इति एतैरुच्यते। तर्हि ब्रह्म प्रतिपादकानां वचनानां का गतिः इति चेत्, यतः वेदं प्रमाणत्वेन स्वीकुर्वन्ति मीमांसकाः, तर्हि वेदे एव ब्रह्म प्रतिपादकानि वचनानि श्रूयन्ते किल इति चेत् तत्र तैः एकः न्यायः उच्यते। किमिति? आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् इति। तर्हि आम्नायो नाम वेदः, वेदस्य सर्वस्यापि क्रियापरत्वेन एव सार्थक्यम्, अतत्परत्वे नाम क्रिया भिन्नपरत्वं यदि तेषां तर्हि तेषां सार्थक्यं नास्ति, अप्रामाण्यमेव तेषां भवति इति एतेषां न्यायो वर्तते। अतः ब्रह्म प्रतिपादकानामपि वेदवचनानां कथञ्चित् क्रियापरत्वमेव साधनीयं। तत्र उपासनादिपरकत्वेन तत्र किं साक्षात् ब्रह्म प्रतिपादकानां वचनानाम् उपासनापरत्वम् उच्यते। यत्र जीवस्वरूपादिनिरूपणं वर्तते, अभेदनिरूपणं वर्तते, तत्सर्वमपि किं यजमानस्य प्राशस्त्यं बोधयितुं, जीवस्य प्राशस्त्यं बोधयितुं वर्तते इत्यादि रूपेण एतैः तत्र समन्वयः क्रियते इति स्थितिः। तत्र उदाहरणमपि एकं दीयते अग्रे, कथं तत्र तैः समन्वयः क्रियते इति। पङ्क्तिं पठन् अर्थं वदामि। आम्नायस्य क्रियापरत्वेन तत्र तात्पर्याभावः। ब्रह्म प्रतिपादकानां वचनानां का गतिः इति चेत्, ब्रह्म प्रतिपादकानि वचनानि तात्पर्येण तमर्थं न बोधयन्ति।
यतः वाक्यानां यस्मिन्नर्थे तात्पर्यं तस्मिन्नर्थे एव तानि वाक्यानि प्रमाणानि भवन्ति इति कृत्वा यद्यपि ब्रह्मप्रतिपादकैः वचनैः सामान्यतया ब्रह्म प्रतिपद्यते ब्रह्म ज्ञायते परन्तु तेषां क्रियापरत्वे एव सार्थक्यं भवति इति कृत्वा तेषां क्रियापरत्वेन एव सार्थक्यं न ब्रह्मप्रतिपादकत्वेन नाम तस्मिन्नेव अर्थे तेषां प्रामाण्यं न ब्रह्मरूपे अर्थे तेषां प्रामाण्यम् इति एतेषाम् आशयो वर्तते तर्हि कथं तेषां समन्वयः इति चेत् तत्र एकम् उदाहरणं दीयते वाचं धेनुमुपासीत इति नाम वाचि धेनुत्वम् आरोप्य उपासना कर्तव्या वाचि धेनुत्वम् आरोप्य तत्र उपासना यथा विधीयते वाचं धेनुमुपासीत इत्यादिषु तद्वत् यत्र ब्रह्म प्रतिपादकानि वचनानि सन्ति जगत्कारणत्वादि प्रतिपादकानि वचनानि सन्ति तत्र सर्वज्ञत्वादि दृष्ट्या जगत्कारणं यत् परमाणु वर्तते यत् परमाण्वादिकं तत्र जगत्कारणत्वेन वर्तते एतैः मीमांसकैरपि जगत्कारणत्वेन परमाणुः एव उच्यते तर्हि परमाण्वादिकमेव जगतः कारणम् इति कृत्वा तत् सर्वज्ञमपि भवति इति तत्र सर्वज्ञत्वादि दृष्ट्या जगत्कारणत्वं सर्वमपि तत्र जगत्कारणं यत् परमाण्वादि तत्र सर्वज्ञत्वादिकम् आरोप्य उपासना कर्तव्या इति अथवा जीवे सर्वज्ञत्वादिकम् आरोप्य अहं ब्रह्मास्मि इत्यादि उपासनाः कर्तव्याः इति उपासनापरकत्वेन ब्रह्म प्रतिपादकानां वचनानां समन्वयः एतैः क्रियते पश्यन्तु किन्तु वाचं धेनुमुपासीत इतिवत् सर्वज्ञत्वादि दृष्ट्या जगत्कारणं परमाण्वादि सर्वज्ञत्वादि दृष्ट्या जगत्कारणं यत् परमाण्वादि जीवो वा यः वर्तते जीवो वा उपास्यः इति जीवो वा जगत् किं सर्वज्ञत्वादि दृष्ट्या उपास्यः अहं ब्रह्मास्मि इत्यादि रूपेण अथवा जगत्कारणं परमाण्वादि एव तया दृष्ट्या उपास्याः इति तत्र एतैः ब्रह्मप्रतिपादकानां वचनानां समन्वयः प्रदर्श्यते इति मीमांसकानां सिद्धान्तः अतः ब्रह्म नास्ति अतः जीवेश्वरयोः अभेदोऽपि नास्ति इति एतेषां सिद्धान्तः वर्तते इतः परं तार्किकाणां सिद्धान्तः निरूप्यते तार्किकाः नैयायिकाः वैशेषिकाश्च तेषां सिद्धान्तः इतः परं निरूप्यते सर्वज्ञः ईश्वरः जगत्कारणत्वेन वर्तते सर्वज्ञः ईश्वरः जगत्कारणम् इति एतैः अङ्गीक्रियते सः नित्यज्ञानाश्रयः नित्य इच्छाश्रयः नित्यकृतिमान् च इति एतैः अङ्गीक्रियते यः ईश्वरः वर्तते सः नित्यज्ञानादीनाम् आश्रयः भवति वेदान्तसिद्धान्तेन अयं भेदः एतेषाम् इति यः आत्मा जगत्कारणं भवति सः किं ज्ञानस्वरूपः इति अस्माकं सिद्धान्तः एतैस्तु सः ईश्वरः ज्ञानाश्रयः परन्तु तत् ज्ञानं नित्यम् इति एतैः उच्यते नित्यज्ञानाश्रयः नित्यज्ञानादीनाम् आश्रयः आदिशब्देन इच्छाकृत्योः परिग्रहः तर्हि नित्यज्ञानस्य आश्रयः नित्य इच्छायाः आश्रयः नित्यकृतेराश्रयः इति ईश्वरस्य निरूपणम् एते कुर्वन्ति जीवस्तु अनित्यज्ञानस्य आश्रयः अनित्य इच्छायाः आश्रयः अनित्यकृतेराश्रयश्च भवति इति कृत्वा अयम् ईश्वरात् भिन्नः एव इति एतेषां सिद्धान्तः तर्हि इतोपि एकः विषयः एतैः निरूप्यते किमिति चेत् अयम् ईश्वरः न श्रुतिगम्यः अपि तु अनुमानगम्यः इति यतः वेदः ईश्वरोक्तत्वात् प्रमाणम् इति एतेषां सिद्धान्तः अतः ईश्वरस्य अस्तित्वे न श्रुतिः प्रमाणम् अपि तु एतैः अनुमानमेव परमं प्रमाणम् इति अङ्गीक्रियते इति कृत्वा तेनैव प्रमाणेन ईश्वरसिद्धिमपि इमे उपपादयन्ति तत्र तर्कसङ्ग्रहादिग्रन्थेषु अनुमानमपि अस्माभिः श्रुतं स्यात् चित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् इति आदौ कश्चित् कर्ता तत्र अस्ति इति साध्यते अनन्तरं स च कर्ता जीवः अन्ये केऽपि न भवितुमर्हन्ति इति कृत्वा अन्ते चेतनः कश्चित् ईश्वराख्यः पदार्थः सिद्ध्यति
इति इमे उपपादयन्ति। तत्र क्षित्यङ्कुरादिकं सकर्तृकं नाम कर्तृसहितम् इति। तर्हि कर्ता तत्र सिद्ध्यति प्रथमम्। अनन्तरं स च कर्ता कः भवितुमर्हति? जीवः वा अन्ये केचित् भवितुमर्हन्ति वा इति चेत् न ते सर्वे न भवितुमर्हन्ति इति पारिशेषात् अन्ते सर्वज्ञः ईश्वरः एव तत्र जगत्कारणम् इति नैयायिकाः उपपादयन्ति। पंक्तिं पठामि। अस्ति नित्यज्ञानादिमान् ईश्वरः सर्वज्ञः पृथिव्यादि कार्यलिङ्गानुमितः। पृथिव्यादि कार्यलिङ्गेन हेतुना अनुमितः अनुमितः अयं सर्वज्ञः ईश्वरः अस्ति इति एतेषां सिद्धान्तः। परन्तु अल्पज्ञेन किं सर्वज्ञस्य नित्येन नित्येन सर्वज्ञेन ईश्वरेण जीवस्य भेदः वर्तते इति एतेषां सिद्धान्तः। तदेव लिखन्ति स च ईश्वरः सर्वज्ञः जीवात् भिन्नः एव इति तार्किकाः। इति तार्किकाणां सिद्धान्तः जातः। इतः परं बौद्धानां सिद्धान्तः उच्यते क्षणिकः सर्वज्ञः इति सौगताः। तत्र बुद्धः सुगतः इति शब्देन उच्यते। बुद्धः सुगतः, बौद्धाः सौगताः। तेषां सिद्धान्तः कः? ईश्वरः वर्तते, सः ईश्वरः अपि क्षणिकः। यद्यद् लोके दृश्यते सर्वमपि, यद्यद् लोके वर्तते दृश्यते सर्वमपि क्षणिकं, तर्हि ईश्वरोऽपि क्षणिकः एव, परन्तु सः सर्वज्ञः। जीवस्तु अल्पज्ञः इति कृत्वा जीवेश्वरयोः भेदस्तु अस्ति इति एतेषामपि सिद्धान्तो वर्तते। कथं क्षणिकोऽपि सर्वज्ञो भवति इत्यादि विचारास्तु तद्दर्शने एव द्रष्टव्याः। इतः परं पातञ्जलाः नाम योगिनः किं वदन्ति इति चेत् ईश्वरः एतैः अङ्गीक्रियते। तत्र सांख्यानां योगिनां तावत् मतसाम्यं वर्तते। सर्वथा तैः सांख्यैः यानि तत्त्वानि निरूप्यन्ते तान्येव तत्त्वानि एतैरपि निरूप्यन्ते। 25 तत्त्वानि एतैः निरूप्यन्ते, परन्तु एतैः ईश्वरः इति अपरमेकं तत्त्वम् अङ्गीक्रियते। तत्तु प्रधान किं सांख्यैः नाङ्गीक्रियते इति एतेषां विशेषः। तर्हि सः ईश्वरः कीदृशो वर्तते इति चेत् तत्र सूत्रमपि वर्तते। क्लेशकर्म विभागाशयैरपरामृष्टः पुरुषविशेष ईश्वरः इति। तर्हि क्लेशः कर्म विपाकः आशयः एतैः सर्वैः अपरामृष्टः असम्बद्धः यः ज्ञानस्वरूपः नित्यज्ञानस्वरूपः वर्तते स एव सर्वज्ञः ईश्वरः इति एतेषां सिद्धान्तो वर्तते। अत्र क्लेशो नाम कः इति चेत् अविद्या, अस्मिता, रागः, अभिनिवेशः। अविद्यास्मिता, रागः, द्वेषः, अभिनिवेशः इति पञ्च क्लेशाः इत्युच्यन्ते। एतैः क्लेशैः अपरामृष्टः असम्बद्धः अयम् ईश्वरः। एवमेव कर्म इत्यनेन विहितं, प्रतिषिद्धं, मिश्रम् इति त्रिविधं कर्म एतैरुच्यते। त्रिभिः कर्मभिः अपि अपरामृष्टः असम्बद्धः अयम् ईश्वरः। एवमेव विपाको नाम कर्मफलम्। एतैः त्रिभिः कर्मभिः प्राप्यमाणं यत् फलं तत्फलं विपाकः इति शब्देन उच्यते। तेन विपाकेन अपि असम्बद्धः अयम् अपरामृष्टः अयम्। एवमेव आशयैः, आशयो नाम संस्कारः। तत्र कर्मभिः जायमानः यः संस्कारः फलजनकः संस्कार शब्देन उच्यते। सः संस्कारः एव अत्र आशय शब्देन उच्यते। तेन आशयेन अपि तैः आशयैरपि संस्कारैरपि असम्बद्धः अपरामृष्टः अयम् ईश्वरः, स च नित्यज्ञानस्वरूपः। तर्हि क्लेशकर्म विपाकाशयैः असम्बद्धः ज्ञानस्वरूपः अयं किं वेदान्तिभिः एतेषां समानता। एतैरपि ज्ञानस्वरूपः ईश्वरः इति अङ्गीक्रियते। परन्तु अयम् ईश्वरः सर्वज्ञो भवति, परन्तु अयं ज्ञानस्वरूपः इति कृत्वा सर्वज्ञः भवति इति एतेषाम् आशयो नास्ति। एतैः किमुच्यते? प्रधानं जगत्कारणम्। ईश्वरः जगत्कारणम् इति एतैः न उच्यते। प्रधानमेव जगत्कारणम्।
तत्र प्रधाने जगत्कारणे यः सत्त्वगुणो वर्तते तत्र प्रतिबिम्बितः अयम् ईश्वरो वर्तते। तत्र प्रधानम् इति यत् जगत्कारणं वर्तते तस्मिन् जगत्कारणे प्रधाने यः सत्त्वगुणः वर्तते तस्मिन् सत्त्वगुणे अयं प्रतिबिम्बितः प्रतिफलितः वर्तते इति कृत्वा सर्वकारणत्वेन सर्वकारणे प्रधाने वर्तमाने सत्त्वगुणे अयं प्रतिबिम्बितः इति कृत्वा अयं सर्वज्ञः भवति इति एतेषां सिद्धान्तो वर्तते। पश्यन्तु अयं सर्वज्ञः असंसारी जीवस्तु संसारी इति कृत्वा जीवेश्वरयोः अवश्यं भेदो वर्तते इति एतेषामपि सिद्धान्तो वर्तते। पश्यन्तु पङ्क्तिं पठामि। क्लेश कर्म विपाकाशयैः अपरामृष्टः नित्यज्ञानादिरूपः प्रधानांश सत्त्वगुण प्रतिफलिततया सर्वज्ञः। तत्र सर्वज्ञत्वे हेतुः किमिति प्रधानांश सत्त्वगुण प्रतिफलितता इति। यतः अयं प्रधानांशभूतेषु तत्त्वगुणेषु प्रतिफलितो वर्तते अतः अयं सर्वज्ञः। अयं सर्वज्ञः संसारी पुरुष विलक्षणः। संसारी पुरुषः यः जीवः वर्तते ततः विलक्षणः एव इति पातञ्जलाः योगिनः वदन्ति। इति सर्वेषां दार्शनिकानां मतीयानां सिद्धान्तम् उक्त्वा स्वसिद्धान्तः उच्यते अद्वितीय परमानन्दः एव ब्रह्म। अद्वितीय परमानन्दः एव ब्रह्म तच्च जीवस्य वास्तवं स्वरूपम्। इदमेव अद्वितीय आनन्दरूपत्वं यद्वर्तते इदमेव जीवस्य वास्तवं स्वरूपम्। यज्जगत्कारणत्वादिकं वर्तते सर्वज्ञत्वादिकं जगत्कारणत्वेन सर्वज्ञत्वादिकं यद्वर्तते तत्सर्वमपि मायाकृतं भवति इति अग्रे वदन्ति। मायया च सर्वज्ञत्वादिविशिष्टं जगदुपादानं निमित्तं च भवति इति औपनिषदाः। मायया सम्बद्धः सन् मायया सम्बद्धः इति कृत्वा मायाकृतं सर्वज्ञत्वादिकं तत्र जगदुपादानत्वं सर्वमपि निमित्तत्वं सर्वमपि तत्र आत्मनि भवति इति औपनिषदाः वेदान्तिनः वदन्ति। एवं वादि विप्रतिपत्तिभिः संदिग्धे तत्पदार्थे औपनिषदपक्ष परिशेषेण तन्निर्णयाय आह भगवान्। नाम वादि विप्रतिपत्तयः एतावता याः उक्ताः एवं संदिग्धे एतैः संदिग्धे अंशे उपनिषत्पक्षः एव परिशेषेण समीचीनः। एतेषां सर्वेषाम् असमीचीनतां निरूप्य अयमेव पक्षः समीचीनः इति निरूपयितुम् अग्रे भगवान् शङ्करः एवं श्लोकं लिखति इति श्लोकस्य अवतरणिका वर्तते। एवं वादि विप्रतिपत्तिभिः संदिग्धे संशयिते संदिग्धे नाम संशयिते इत्यर्थः तत्पदार्थे औपनिषदपक्ष परिशेषेण तन्निर्णयाय औपनिषदपक्षः परिशेषेण अन्ते स एव अवशिष्यते इति तन्निर्णयाय भगवान् शङ्करः वदति न सांख्यं न शैवं न तत् आञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम् इति अयं सिद्धान्तः इतः परं निरूप्यते। किं क्रियते इति चेत् अन्येषां मतानि यानि निरूपितानि सर्वेषामपि निराकरणपुरस्सरम् अन्ते वेदान्तसिद्धान्तः इतः परं स्थाप्यते। तत्र मतेषु श्रुतिविरोधं वा युक्तिविरोधं वा प्रदर्शयन्तः तेषां निराकरणं कुर्वन्ति इति स्थितिः। न सांख्यमिति आदिशब्देन अनुक्तानां संग्रहः। तत्र मीमांसकादेर्मतं वा इति आदिशब्दः प्रयुक्तः खलु तत्र अनुक्तानां श्लोके अनुक्तानां परिग्रहः संग्रहः क्रियते इति। आदौ तावत् सांख्यानां मतं निराकर्तव्यमस्ति तदुच्यते न तावत् अचेतनं जगदुपादानं भवति। अचेतनं प्रधानं जगदुपादानम् इति यद् भवता उच्यते तन्न। किमर्थम् इति चेत् तत्र हेतवः इतः परम् उपपादयिष्यन्ते। तदैक्षत बहुस्यां प्रजायेय इति ईक्षणपूर्विका सृष्टिः श्रूयते। तत्
ऐक्षत ईक्षणम् अकरोत् इति ईक्षणं नाम इच्छा तत्र सर्जन विषयक इच्छाम् अकरोत् इति इदानीम् इच्छा इति यः पदार्थो वर्तते सः चेतनस्य एव भवितुमर्हति न अचेतनस्य इति कृत्वा ईक्षणपूर्विका सृष्टिः अचेतनेन अचेतनस्य जगत्कारणत्वे उपपादयितुं न शक्यते इति कृत्वा अत्र प्रधानम् अचेतनं जगदुपादानम् इति वक्तुं न शक्यते इति एकं निराकरणं जातम् प्रकारान्तरेण पुनः निराक्रियते अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति परमात्मनः जीवरूपेण अनुप्रवेशः यः उपपाद्यते सः ब्रह्मणः अनङ्गीकारे कश्चित् किं ब्रह्म इति परमात्मा वर्तते इति अनङ्गीकारे उपपादयितुं न शक्यते अतः अपि तत्सिद्धान्तः असमीचीनः इत्याशयः अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति जीवात्मत्वव्यपदेशात् इति जीवात्मत्वं तत्र व्यपदिश्यते इदमपि अनुपपन्नं स्यात् इति अपि च येना पुनः प्रकारान्तरेण निराकरणं येनाश्रुतं श्रुतं भवति अमतं मतम् अविज्ञातं विज्ञातम् इति यस्मिन् विज्ञाते सर्वमिदं विज्ञातं भवति तत्र एकविज्ञानेन सर्वविज्ञानम् उपपादितमस्ति तत्र छान्दोग्यश्रुतौ येनाश्रुतं श्रुतं भवत्यमतं मतम् अविज्ञातं विज्ञातमिति रूपेण एकविज्ञानेन एकस्मिन् विज्ञाते सर्वमपि विज्ञातं भवति इति एकविज्ञानेन सर्वविज्ञानं तत्र प्रतिज्ञातमस्ति कुतः तथा प्रतिज्ञातम् इति चेत् सर्वकारणत्वादस्य आत्मनः सर्वकारणत्वात् एतस्मिन् विज्ञाते सर्वमपि विज्ञातं भवति इति अर्थः उक्तः यदि प्रधानं तत्र जगत्कारणम् इत्युच्यते तर्हि तस्मिन् विज्ञाते सर्वं विज्ञातं भवति इति अर्थः वक्तव्यः भवति परन्तु अयमर्थः उपपादयितुं न शक्यते यतः प्रधानं जगत्कारणं चेदपि न सर्वेषां कृते कारणं तत्र तन्मते पुरुषः जीवः यः वर्तते सः पुरुषः जीवश्च एतयोः प्रधानतः उत्पत्तिः नाङ्गीक्रियते इति कृत्वा एकविज्ञानेन सर्वविज्ञानम् इति यत् प्रतिज्ञातं तदपि अनुपपन्नं स्यात् इति आशयेन पंक्तिं लिखन्ति येन अश्रुतं श्रुतं भवत्यमतं मतम् अविज्ञातं विज्ञातमिति यस्मिन् विज्ञाते सर्वमिदं विज्ञातं भवति इति च एकविज्ञानेन सर्वविज्ञान प्रतिज्ञानात् एकविज्ञानेन सर्वविज्ञानं भवति इति प्रतिज्ञानात् प्रतिज्ञा कृता वर्तते इति कृत्वा प्रधानज्ञानेन च तत्प्रकृतिकानां तदप्रकृतिकानां क्षन्तव्यः तत्प्रकृतिकानाम् इति न तदप्रकृतिकानां पुरुषाणां ज्ञातुम् अशक्यत्वात् इदानीम् एकविज्ञानेन सर्वविज्ञानं यदि वक्तव्यं तर्हि सर्वमपि एतस्मात् उत्पन्नम् इति वक्तव्यं परन्तु प्रधानात् सर्वम् उत्पन्नम् इति तैर्नाङ्गीक्रियते तैः पुरुषः प्रधानात् उत्पन्नः इति नाङ्गीक्रियते इति कृत्वा प्रधानज्ञानेन सर्वेषाम् अवगतिः इति वक्तुं न शक्यते अतः अपि प्रधानात् प्रधानं जगत्कारणम् इति वक्तुं न शक्यते अपि च अपरमेकं स्थानमुच्यते ऐतदात्म्यमिदं सर्वं तत् सत्यं स आत्मा तत्त्वमसि इति वचनात् सर्वं यत् जगत् वर्तते तत् सर्वं एतदात्मकं भवति एतदात्मकं नाम कारणात्मकं भवति इत्याशयः एतत् शब्देन तत्र किं कारणमुच्यते एतदात्मकं भवति नाम सर्वमपि जगत् यद्वर्तते सर्वमपि कारणात्मकं भवति तच्च कारणं सत्यं सः आत्मा इति तत्र उक्तम् ऐतदात्म्यम् इदं सर्वं परिदृश्यमानं यत् जगत् तत् एतदात्मकं वर्तते कारणात्मकं वर्तते तच्च कारणं सत्यं स च आत्मा सत्यं सः आत्मा त्वमसि सः आत्मा त्वमसि इति तत्र अभेदेन निर्देशः कृतः वर्तते इति अयम् अभेदनिर्देशोऽपि
तत्र नवकृत्वः यः उपदिष्टो वर्तते सोऽपि अनुपपन्नः एव स्यात् यदि प्रधानं जगत्कारणम्। यतः अत्र साक्षादेव किमिति सर्वम् एतदात्मकं कारणात्मकं भवति, तच्च कारणं सत्यं स च आत्मा इति आत्मनः साक्षात् कथनं कृतं वर्तते। अतः अपि तत्र प्रधानं जगत्कारणम् इति वक्तुं न शक्यते इति आशयेन पंक्तिः ऐतदात्म्यमिदं सर्वं तत् सत्यं स आत्मा तत्त्वमसि इति च तदभेदस्य नवकृत्वः उपदेशात् नवकृत्वः उपदेशात् नवकृत्वः तत्र उपदेशादपि इत्थं प्रधानं जगत्कारणं भवति इति वक्तुं न शक्यते इत्याशयः। ततः पश्चात् साक्षादेव श्रुत्या आत्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इति आत्मनः सकाशात् आकाशस्य उत्पत्तिः भवति इति मुखतः एव साक्षात् उक्तमस्ति इति कृत्वा इदमपि अचेतनस्य प्रधानस्य जगत्कारणत्वे उपपादयितुं न शक्यते। अपि च एतादृशस्य विचित्रस्य प्रपञ्चस्य विशिष्टस्य विचित्रस्य प्रपञ्चस्य सृष्टिः अचेतनेन केनचित् प्रधानेन क्रियते इति उपपादयितुं न शक्यते। अपि च प्रधान महदादि पदार्थाः ये वर्तन्ते तत्र सूत्रभाष्ये अपि एतेषां सर्वेषां प्रधान महदादीनाम् अस्तित्वे एव प्रमाणं नास्ति इति कृत्वा ततः जगदुत्पद्यते इति वक्तुं न शक्यते इति भाष्यकारैरपि उक्तमेव। तदेव अत्र इमेपि कथयन्ति किमिति तस्माद्वा एतस्माद् आत्मन आकाशः सम्भूतः इति श्रुत्यन्तरात् अचेतनस्य जगत्कारणत्वे विचित्र रचना अनुपपत्तेः विचित्र विशिष्टस्य जगतः उत्पत्तिः उपपादयितुं शक्यते। अपि च प्रधान महदादेः अप्रामाणिकत्वाच्च तेषाम् अस्तित्वे एव प्रमाणं नास्ति। अतः अप्रमाणीभूतानां तेषां सकाशात् अथवा अप्रमाणीभूतेन प्रधानेन सकाशात् जगतः उत्पत्तिः भवति इति कथं वक्तुं शक्यते? न वक्तुं शक्यते इति कृत्वा न सांख्यमतं साधु सांख्यमतं न साधु इति सांख्यमतं निराकृतमस्ति। एतावता प्रबन्धेन यदुक्तं तदेव आदाय पाशुपतं पाञ्चरात्रिकं जैनं मतं सर्वमपि निराकर्तुं शक्यते एव। यतः तत्र तत्त्वमसि इत्यादि नवकृत्वः अभेदोपदेशः कृतः अस्ति। अहं ब्रह्मास्मि इत्येवं सर्वम् अभेदोपदेशः कृतः अस्ति इति कृत्वा तत्र पाशुपतं पाञ्चरात्रिकं जैनं यद्यत् मतं वर्तते तत्सर्वमपि श्रुतियुक्तिबाधितम् इति साक्षात् तावता एव प्रबन्धेन तस्य निराकरणं क्रियते। पुनः तत्र अधिकः विचारः ग्रन्थकारैः न क्रियते। एवं पाशुपतं पाञ्चरात्रिकं जैनञ्च मतं श्रुतियुक्तिबाधितत्वात् अयुक्तम्। श्रुतयश्च तत्त्वमसि अहं ब्रह्मास्मि इत्याद्याः भवन्ति। इदं सर्वं यदयमात्मा इत्थं सर्वं श्रुतयः सन्ति। अपि च नेह नानास्ति किञ्चन इति सर्वस्यापि मृषात्मता अपि तत्र प्रतीयते इत्येवम् इमे एताः सर्वाः श्रुतयः तात्पर्येण तमर्थं बोधयन्ति इति कृत्वा तस्मिन् अर्थे तेषां प्रामाण्यमस्ति। अतः एतेषां सर्वेषाम् अप्रामाण्यम् इति आशयः। इतः परं मीमांसकानां सिद्धान्तः यः वर्तते तस्य खण्डनं क्रियते। अत्र कश्चित् विशेषः अस्ति, सम्यक् मनः स्थापनीयम्। तत्र मीमांसकैः किमुक्तम्? सर्वेषां श्रुतीनां विधिशेषत्वं वर्तते, विध्यङ्गत्वं वर्तते। अतः ब्रह्म प्रतिपादकानि वचनानि अपि न ब्रह्मणि प्रमाणानि अपितु तेषामपि विधिशेषत्वेन एव प्रामाण्यम् इति तैरुक्तम्। किमिति? यानि वेदवचनानि ब्रह्म प्रतिपादयन्ति तेषां सर्वेषामपि यथा कर्म प्रतिपादकानां वचनानां वेदशेष किं विधिशेषत्वेन किं कर्माङ्गत्वेन सार्थक्यं भवति, तद्वत् एतेषामपि ब्रह्म प्रतिपादकानां वचनानां कर्माङ्गत्वेन विधिशेषत्वेन एव सार्थक्यं वक्तव्यम् इति कृत्वा ब्रह्मणि अर्थे तस्मिन् तेषां प्रामाण्यं नास्ति। अतः ब्रह्म नास्ति इति मीमांसकानां सिद्धान्तः उक्तः। तत्र उच्यते
विधिशेषत्वम् एव एतेषाम् असिद्धम् इति। ब्रह्मप्रतिपादकानां वचनानां विधिशेषत्वम् अस्ति इति कृत्वा ब्रह्मणि तेषां प्रामाण्यं नास्ति इत्युक्तं किल। ब्रह्मप्रतिपादकानि वचनानि विधिशेषाणि भवन्ति, विध्यङ्गत्वं प्राप्नुवन्ति। अतः ब्रह्मप्रतिपादकानां वचनानां ब्रह्मणि प्रामाण्यं नास्ति इति उक्तं खलु। तत्र उच्यते ब्रह्मप्रतिपादकानां वचनानां विधिशेषत्वं भवता उपपादयितुं न शक्यते इति। तर्हि तत्र सः वदति अर्थवादाधिकरणन्यायेन तत्र विधिशेषत्वं वक्तुं शक्यते किल इति। अर्थवादाधिकरणन्यायः कः इति चेत् तत्र किमिति आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थानामिति यः सिद्धान्तः वर्तते तदादाय अर्थवादाधिकरणन्यायेन अर्थवादाधिकरणे एकः न्यायः स्थाप्यते। तत्र कः न्यायः स्थाप्यते किम् उदाहरणमिति इतः परं निरूप्यते, पश्यामः। तत्र एकं वचनं श्रूयते, किमिति वायुर्वै क्षेपिष्ठा देवता इति। वायुर्वै क्षेपिष्ठा देवता इति एकं वचनं श्रूयते। एतस्य वचनस्य यः स्वार्थो वर्तते तस्य स्वार्थः कः? वायुः शीघ्रगामी देवता इति। वायुः क्षेपिष्ठा देवता, वायुर्वै क्षेपिष्ठा देवता नाम वायुः शीघ्रगामी देवता इत्यर्थः। अयम् अर्थः यद्यपि अस्य वाक्यस्य वर्तते, परन्तु अस्मिन् अर्थे अस्य प्रामाण्यं नास्ति। नाम यत्किञ्चित् वाक्यमस्तु वेदवाक्यं तत् प्रयोजनवदर्थप्रतिपादकं सदैव सार्थकं भवति इति एतेषां सिद्धान्तः। किमिति यत्किञ्चित् वेदवाक्यमस्तु तत् प्रयोजनवन्तम् अर्थं प्रतिपादयति चेदेव तत् सार्थकमिति। किमर्थं प्रयोजनवन्तम् अर्थं प्रतिपादयेत् सर्वमपि वाक्यम् इति चेत् तत्र स्वाध्यायोऽध्येतव्यः इत्यनेन एतेषां सर्वेषाम् अध्ययनं विहितमस्ति। तत्र च स्वाध्यायो नाम वेदः, अयं सर्वोऽपि वेदः प्रयोजनवन्तमेव अर्थं बोधयति। अतः एतेषां सर्वेषाम् अध्ययनं तत्र विहितं। तर्हि अस्यापि वाक्यस्य प्रयोजनवदर्थप्रतिपादकत्वम् अवश्यं वक्तव्यम्। कश्चन तादृशः अर्थः अस्य वाक्यस्य वक्तव्यः यत् प्रयोजनवत् स्यात् इति कृत्वा यदि केवलं वायुः शीघ्रगामी देवता इति अर्थः अस्य वाक्यस्य उच्यते तर्हि तेन किमपि प्रयोजनं नास्ति इति कृत्वा अस्य वाक्यस्य विधिशेषत्वम् उच्यते। कथं विधिशेषत्वम् उच्यते इति चेत् तदर्थं किञ्चित् इदम् अवगन्तव्यमस्ति। कश्चन गुरुः शिष्यं वदति गामानय इति। कश्चन गुरुः शिष्यं वदति गामानय इति। तत ऊर्ध्वं सः गाम् आनयितुं प्रवृत्तो भवति इति स्थितिः। अत्र गामानय इति वचनं श्रुत्वा, आनय इति वचनं श्रुत्वा तस्य काचित् प्रेरणा जायते, काचित् तस्य प्रेरणा जायते। ततः तद्वाक्यं पदं श्रुत्वा तस्य काचित् प्रेरणा जायते, तया प्रेरणया सः अग्रे प्रवृत्तो भवति आनयन क्रियायाम् इति तत्र स्थितिरस्ति। तत्र मीमांसकैः क्रियापदं श्रुत्वा या प्रेरणा जायते किल, प्रेरणारूपः यः अर्थः प्रतीयते तदेव शाब्दी भावना इति इमे वदन्ति। एवमेव अग्रे प्रवृत्तिः जायते किल, सा प्रवृत्तिरेव आर्थी भावना इति उच्यते। इत्थं तत्र भावनाख्यं पदार्थं मीमांसकाः तत्र निरूपयन्ति। सर्वत्र क्रियासु आदौ या प्रेरणा प्रतीयते सा शाब्दी भावना, या प्रवृत्तिः प्रतीयते सा आर्थी भावना इति शाब्दी भावनाम् आर्थी भावनां च सर्वत्र इमे निरूपयन्ति। अत्र इदानीम् अस्माकम् अपेक्षिता शाब्दी भावना वर्तते। शाब्दी भावना नाम प्रेरणा। गुरुवाक्यं श्रुत्वा तत्र क्रियापदे लिङ्गादिकं श्रुत्वा तस्य आदौ प्रेरणा प्रतीयते, नाम अयं गुरुः मां तस्यां क्रियायां प्रेरयन् अस्ति इति प्रेरणा या प्रतीयते सा शाब्दी भावना इत्युच्यते। सर्वापि भावना अंशत्रयम् अपेक्षते, साध्यं साधनम् इति कर्तव्यता इति।
यथा शाब्दी भावना प्रेरणा रूपा अंशत्रयम् अपेक्षते किं साध्यं साधनम् इति कर्तव्यता इति एवमेव आर्ति भावना प्रवृत्ति रूपा आर्ति भावना अपि अंशत्रयम् अपेक्षते साध्यं साधनम् इति कर्तव्यता इति सा इदानीं प्रकृते नापेक्षिता प्रकृते शाब्दी भावना अपेक्षते अस्माकं तत्र तर्हि पश्यन्तु गामानय इति वाक्यं श्रुत्वा तस्य या प्रेरणारूपा शाब्दी भावना प्रतीयते तस्याः शाब्दी भावनायाः साध्यत्वेन प्रवृत्तिः नाम आर्ति भावना अन्वेति नाम प्रेरणया किं साध्यम् इति चेत् प्रेरणया प्रवृत्तिः साध्या आनय इति पदं श्रुत्वा तस्य प्रेरणा भवति प्रेरणया किं कर्तव्यं तेन अग्रे प्रवृत्तेन भवितव्यम् इति तत्र प्रवृत्तिः आर्ति भावना या वर्तते सा एव साध्यांशत्वेन तत्र अन्वयं प्राप्नोति तस्य शाब्दी भावनायाः प्रेरणारूपायाः साध्यत्वेन आर्ति भावना प्रवृत्तिः अन्वेति साधनाकांक्षायां तावत् यः साधनांशः तत्र वर्तते तत्र तावत् लिङ्गादिज्ञानम् अन्वयं प्राप्नोति नाम गामानय इति वाक्यं श्रुत्वा यदि सः तत्र आनय इत्यादिषु विधिप्रत्ययादिकं श्रूयते इति नैव अवगच्छति तर्हि तस्य प्रेरणा एव न भवितुमर्हति इति कृत्वा तत्र साधनांशेन साधनांशे साध्याकांक्षा साधनाकांक्षा वर्तते किल तत्र साधनाकांक्षायां लिङ्गादिज्ञानं तत्र अन्वयं प्राप्नोति तत ऊर्ध्वम् इति कर्तव्यता इति आकांक्षा वर्तते किल तत्र गामानय इति वाक्यं श्रुत्वा कदाचित् सः प्रवृत्तः न स्यादपि प्रेरणा लब्धा चेदपि कदाचित् प्रवृत्तो न स्यात् तया प्रेरणया अवश्यं तत्साध्यं प्रवृत्तिः साधनीया चेत् किञ्चित् तत्र अर्थवादादिकं नाम इदं क्रियते चेत् भवता इदं प्राप्यते इत्यादि स्तुतिः क्रियते किल सा स्तुतिरेव तत्र इति कर्तव्यताकांक्षायाम् अन्वयं प्राप्नोति इति प्रेरणारूपायां शाब्दी भावनायां वर्तमानाः आकांक्षाः तिस्रः साध्याकांक्षा साधनाकांक्षा इति कर्तव्यताकांक्षा इति तत्र साध्याकांक्षायाम् आर्थी भावना प्रवृत्तिः अन्वयं प्राप्नोति साधनाकांक्षायां लिङ्गादिज्ञानम् अन्वयं प्राप्नोति इति कर्तव्यताकांक्षायां स्तुत्यादि प्रतिपादकः अर्थवादः अन्वयं प्राप्नोति प्रकृते किमर्थम् इदम् अयं प्रबन्धः कुतः उक्तः इति चेत् अत्र वायुर्वै खेपिष्ठा देवता इत्यनेन वायुः शीघ्रगामी देवता इति अर्थः उक्तः सम्यक् तस्य निकटे एव अपरं वाक्यं श्रूयते यतः इदं वाक्यं प्रयोजनवन्तम् अर्थं न प्रतिपादयति इति कृत्वा तस्मिन् अर्थे तस्य प्रामाण्यं नास्ति तर्हि कुत्र तस्य प्रामाण्यं भवति इति चेत् तस्य वाक्यस्य निकटे एव एकं वाक्यं श्रूयते किमिति वायव्यं श्वेतमालभेत भूतिकामः इति भूतिकामम् उद्दिश्य वायुदेवताकः यागः अत्र विधीयते भूतिकामम् उद्दिश्य वायुदेवताकः यागः अत्र विधीयते तर्हि वायुदेवताकः यागः यः वर्तते यः अत्र विधीयते तत्र विधिप्रत्ययं श्रुत्वा यथा पूर्वम् आनय इति श्रुत्वा शाब्दी भावना आर्ति भावना च उत्पन्ना तद्वदत्रापि शाब्दी भावना आर्ति भावना च भवति तत्र प्रेरणारूपाया शाब्दी भावना वर्तते तत्र साध्यत्वेन साध्याकांक्षायाम् आर्ति भावना प्रवृत्तिरूपा आर्ति भावना अन्वयं प्राप्नोति साधनाकांक्षायां तावत् लिङ्गादिज्ञानं तत्र आलभेत वायव्यं श्वेतम् आलभेत इति आलभेत इत्यत्र यद् लिङ्गादिकं वर्तते तद् ज्ञानम् अन्वयं प्राप्नोति तत्र इति कर्तव्यताकांक्षायां तावत् तत्र इति कर्तव्यताकांक्षायां तावत् किमन्वेति वायुर्वै क्षेपिष्ठा देवता इत्यनेन यः अर्थः उक्तः सः अर्थः अन्वयं प्राप्नोति कथम् इति चेत् अत्र वायव्यं श्वेतमालभेत भूतिकामः इत्यत्र वायुदेवताकः अयं यागः किल तर्हि वायोः स्तुतिः क्रियते तत्र
किमिति वायुः शीघ्रगामी देवता यतः वायुः शीघ्रगामी देवता अतः एतादृशयागकरणेन भवतः शीघ्रं फलं लभ्यते इति तस्य वाक्यस्य स्तुतौ तात्पर्यम् न तु वायुः शीघ्रगामी देवता इति तावता एव अर्थे अत्र यः यागे देवतात्वेन श्रूयते तस्य स्तुतिः तत्र तात्पर्यं वर्तते तस्य वाक्यस्य तर्हि तस्य वाक्यस्य स्तुतिः तात्पर्यार्थः तस्मिन्नेव अर्थे तस्य वाक्यस्य तात्पर्यं वर्तते तद्वाक्यम् एतस्य वाक्यस्य या शाब्दी भावना वर्तते वायव्यं श्वेतमालभेद भूतिकामः इत्यत्र प्रतीयमाना या शाब्दी भावना तस्याः शाब्दी भावनायाः इति कर्तव्यताकांक्षायाम् अन्वयं प्राप्नोति इति यतः अस्यापि शाब्दी भावनायाः इति कर्तव्यताकांक्षा वर्तते तस्य तावत् किं भावयेयम् इत्याकांक्षा वर्तते यतः तस्य किं केवलं वायुः शीघ्रगामी देवता इति कथनेन तस्य प्रयोजनं न सिद्ध्यति इति कृत्वा तस्य प्रयोजनवदर्थप्रतिपादकत्वरूप आकांक्षा वर्तते किं साधनीयं किं साध्यं मया इति तस्य आकांक्षा वर्तते अस्य तावत् इति कर्तव्यताकांक्षा वर्तते इति कृत्वा अस्य तस्य च उभयोः आकांक्षासत्त्वे परस्परम् आकांक्षया तयोः परस्परम् अन्वयो भवति इति तत्र उच्यते तत्र दग्धाश्वरथन्यायः एकः अत्र उच्यते तत्र कश्चित् मार्गे गच्छन् राजा रथेन अश्वैः गच्छन् अस्ति तत्र मार्गे एव तस्य रथो नष्टः केवलम् अश्वाः शिष्टाः मार्गे सः चिन्ताक्रान्तः पश्यन् वर्तते पुरतः एकः वर्तते यस्य रथः केवलं वर्तते अश्वाः न सन्ति तथा सति तस्य अश्वाकांक्षा अस्ति अस्य रथाकांक्षा अस्ति एवं परस्परम् उभयोः आकांक्षावत्वात् तयोः परस्परं यथा अन्वयो भवति तद्वत् अस्य वायुर्वै क्षेपिष्ठा देवता इति वाक्यस्य प्रयोजनवदर्थपरत्वं वक्तव्यमिति कृत्वा तस्य किं भावयेयम् इत्याकांक्षा वर्तते अस्याः शाब्दी भावनायाः इति कर्तव्यताकांक्षा वर्तते इति तस्याः इति कर्तव्यताकांक्षायाः परिपूरकत्वेन इदं वाक्यं तत्र अन्वयं प्राप्नोति इति समाधानं तैः उच्यते तर्हि किमर्थम् उक्तं तत्र इदं वाक्यं प्रयोजनवन्तम् अर्थं न बोधयति स्वार्थे तस्य किमपि प्रयोजनं नास्ति इति कृत्वा अत्र अर्थवादन्यायः प्रवृत्तः किमिति अर्थवादवाक्यानां विधिशेषत्वं भवति इति यः न्यायो वर्तते सः अत्र कुतः प्रवर्तते यतः अस्य स्वार्थे किमपि प्रयोजनं नास्ति इति कृत्वा परन्तु वेदान्तवाक्यानां स्वार्थे एव प्रयोजनं वर्तते यतः वेदान्तवाक्यानां ज्ञानात् वेदान्तवाक्यजन्यज्ञानात् साक्षादेव परमानन्दप्राप्तिः निर्विशेष सुखप्राप्तिः भवति निःश्रेयसप्राप्तिः भवति इति कृत्वा तादृशं प्रयोजनवन्तम् अर्थमेव साक्षात् वेदान्तश्रुतिः बोधयति इति कृत्वा प्रयोजनवन्तम् अर्थं न बोधयेत् यदि न बोधयति तर्हि विधिशेषत्वम् अस्य अपेक्षते स्म परन्तु प्रयोजनवन्तमेव अर्थं श्रुतिः वेदान्तश्रुतिः बोधयति इति कृत्वा तस्य विधिशेषत्वं कथनीयम् इति नास्ति तेषां स्वार्थे एव प्रामाण्यमस्ति अतः यतः तेषां स्वार्थे एव प्रामाण्यमस्ति अतः तत्प्रतिपादकं ब्रह्म तत्प्रतिपादितं ब्रह्म यद् वर्तते तत् प्रामाणिकमेव वर्तते इति सिद्धान्तः पश्यन्तु पंक्तिं पठामि पंक्तिं पठन् एकवारम् अर्थं वदामि न च विधिशेषत्वात् श्रुतिः न ब्रह्म प्रतिपादयति इति मीमांसकमतं युक्तम् असिद्धत्वात् विधिशेषत्वस्य विधिशेषत्वम् अस्याः वेदान्तश्रुतेः असिद्धम् कुतः किम् अर्थवादाधिकरणन्यायेन तर्हि विधिशेषत्वमस्तु अस्ति खलु इति प्रश्ने तस्य निरूपणमग्रे न च अर्थवादाधिकरणन्यायात् विधिशेषत्वम् अर्थवादाधिकरणन्यायेन विधिशेषत्वमस्तु इति चेत् न तदपि न सम्भवति वैषम्या अर्थवादाधिकरणन्याय प्रवृत्तये
इदं स्थानं न, यतः तत् येषु स्थानेषु प्रवर्तते तदपेक्षया अस्य वैलक्षण्यम् अस्ति। किं वैलक्षण्यम् इति चेत् तदग्रे निरूपयन्ति। स्वतः प्रयोजनवदर्थ अप्रतिपादकानां स्वतः एव प्रयोजनवन्तम् अर्थं प्रतिपादयितुम् असमर्थानां वायुर्वै क्षेपिष्ठा देवता इत्येवमादीनां स्वाध्याय विधि ग्रहणान्यथानुपपत्त्या तेन स्वाध्याय विधिना एतेषाम् अध्ययनं विधीयते इति कृत्वा अवश्यमेव प्रयोजनवान् अर्थः अनेन वक्तव्यः अस्ति। अतः तस्य प्रयोजनवान् अर्थः कश्चित् कल्पनीयः अस्ति। यतः स्वाध्याय विधिना अस्य अध्ययनं विहितमस्ति, अतः अवश्यम् एतेषां वाक्यानां प्रयोजनवदर्थ अप्रतिपादकानां साक्षात् प्रयोजनवदर्थ अप्रतिपादकानां प्रयोजनवदर्थपरत्वं कल्पनीयमस्ति, प्रमाणेन कल्पनीयमस्ति इति स्थितौ पश्यन्तु। स्वाध्याय विधि ग्रहणान्यथानुपपत्त्या प्रयोजनवदर्थपरत्वे कल्पनीयं वर्तते इति स्थितौ शाब्दी भावनेति कर्तव्यता इति कर्तव्यतांश साकांक्षस्य विधेः तत्र यः यद् विधिवाक्यमस्ति किमिति वायव्यं श्वेतमालभेत भूतिकामः इति विधेः या शाब्दी भावना अस्य विधेः या शाब्दी भावना तस्याः इति कर्तव्यतांशः यः वर्तते तस्य तद्विषयक आकांक्षा अस्य विधेः वर्तते। अस्य विधेः या शाब्दी भावना तस्याः शाब्दी भावनायाः इति कर्तव्यताकांक्षा वर्तते, तस्य च प्रयोजनवदर्थपरत्वं कल्पनीयं वर्तते इति परस्परम् आकांक्षा एतयोः वर्तते। अतः संप्रदानभूत देवतादिस्तुतिद्वारेण संप्रदानभूत देवता नाम यं प्रति हविः दीयते सा संप्रदानभूत देवता इत्युच्यते। प्रकृते संप्रदानभूत देवता नाम वायुदेवता, तर्हि संप्रदानभूत देवतादिस्तुतिद्वारेण तदंशपूरकत्वात् नष्टाश्वदग्धरथन्यायेन न्यायस्यापि अर्थः उक्तः अस्ति। नष्टाश्वदग्धरथन्यायेन तदुभय एकवाक्यता इति अर्थवादाधिकरणे निर्णीतम्। परन्तु कः भेदः अस्ति तत्र स्वतः प्रयोजनवदर्थ अप्रतिपादकानां वचनानाम् एवं विधिशेषत्वं वक्तव्यमिति, परन्तु वेदान्तवाक्यानां तावत् स्वतः एव प्रयोजनवदर्थ प्रतिपादकत्वं वर्तते इति कृत्वा तेषां पुनः विधिशेषत्वं कथनीयम् इति नास्ति नियमः। किमु वक्तव्यं? विधयः एव अंतःकरण शुद्धि द्वारा तच्छेषतां प्राप्नुवन्ति। वेदान्तवाक्य प्रतिपादिते अर्थे शेषत्वं प्राप्नुवन्ति, अंगत्वं प्राप्नुवन्ति इति अस्मत् सिद्धान्तः। पश्यन्तु, वेदान्तवाक्यजन्यज्ञानाच्च साक्षादेव वेदान्तवाक्यजन्यज्ञानात् साक्षादेव परमानन्दप्राप्तिः निःशेष दुःख निवृत्तिश्च पुरुषार्थः लभ्यते इति निराकांक्षत्वात् तत्र प्रयोजनवान् अर्थः साक्षादेव तेन वाक्येन प्रतिपाद्यते इति कृत्वा पुनः तत्र आकांक्षा प्रयोजनवान् अर्थः मया वक्तव्यः इति आकांक्षा नास्ति इति कृत्वा तस्य विधिशेषत्व संभावना अपि नास्ति। अन्य विधिशेषत्व संभावना अन्यशेषत्व संभावना इति। प्रत्युत किमु वक्तव्यं? विधयः एव अंतःकरण शुद्धि द्वारा फलाभिसन्धिं विना क्रियमाणानां कर्मणां किं चित्तशुद्धिः प्रयोजनम् इति उच्यते। तत्र किमिति विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इत्यादि वाक्येषु यज्ञानां फलाभिसन्धिरहिततया अनुष्ठीयमानानां
अंतःकरण शुद्धि परमं प्रयोजनम् अंतःकरण शुद्धि द्वारा शुद्ध्या एव परमानंद प्राप्ति ब्रह्मज्ञानं भवति इति कृत्वा एवं अंतःकरण शुद्धि द्वारा तच्छेषता एव तेषां वर्तते न तु विधिशेषत्वं वेदान्तवाक्यानाम् इति आशयेन लिखितं प्रत्युत विधयः एव अंतःकरण शुद्धि द्वारा तच्छेषतां भजन्ते इति तस्मात् प्रयोजनवत् अबाधित अज्ञात ज्ञापकत्वेन वेदान्तानां स्वतः एव प्रामाण्यात् वेदान्तानां स्वार्थे प्रामाण्यमस्ति यतः ते प्रयोजनवन्तम् अर्थं बोधयन्ति अबाधितम् अर्थं बोधयन्ति अज्ञातं च अर्थं बोधयन्ति इति कृत्वा प्रयोजनवदर्थबोधकत्वेन अबाधितार्थबोधकत्वेन अज्ञातार्थबोधकत्वेन च वेदान्तानां स्वतः एव प्रामाण्यात् अस्त्येव ब्रह्म इति न वेदान्त न मीमांसक मतसिद्धिः इति मीमांसकानां मतं खण्डितमस्ति। समयः अस्ति वा? इतोपि 5 निमेषाः अपेक्षन्ते विषयः समाप्यते। प्रवीणाचार्य समापयामः आचार्य। हा नाम निरूप्य समापयामि वा? कथमपि भवितुमर्हति भवताम् अनुकूलं। 5 निमेषाः वर्तन्ते 5 निमेषाः अपेक्षिताः तदुक्त्वा समापयामि। एवम् अत्र किमपि व्याख्यातव्यं नास्ति बहु केवलं पङ्क्तिं पठित्वा अर्थं वदामि। तार्किकादीनां च मतं तत्त्वमसि अहं ब्रह्मास्मि अयमात्मा ब्रह्म सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यादि श्रुतिबाधितं यतः तैः किमिति जीवः ईश्वरात् भिन्नः इत्युच्यते परन्तु तात्पर्येण तत्त्वमसि अहं ब्रह्मास्मि अयमात्मा ब्रह्म इत्यादि महावाक्यानि जीवब्रह्मणोः ऐक्यं बोधयन्ति यतः तात्पर्येण तासां श्रुतीनां सह अर्थः वर्तते अतः तद्विरुद्धत्वात् अयं सिद्धान्तः अयुक्तः जीवब्रह्मणोः भेदः वर्तते इति यः सिद्धान्तः सः अयुक्तः इति। अपि च ईश्वरः ज्ञानाश्रयः इति तैरुच्यते परन्तु तत्र सत्यं ज्ञानमनन्तं ब्रह्म इति ज्ञानस्वरूपः आत्मा उच्यते अतः अपि तेषां मतम् असमीचीनम् इति। तत्र आदिशब्देन पातञ्जलानां मतमपि निराकृतं द्रष्टव्यं यतः पातञ्जलैरपि तदेव जीवेश्वरयोः भेदः उक्तः पुनः तत्त्वमसि इत्यादिभिः तात्पर्येण तयोरभेदः उच्यते इति कृत्वा अपि तेषामपि मतम् असमीचीनमेव इति। अपि च अग्रे एकमेवाद्वितीयं ब्रह्म नेह नानास्ति किञ्चन इत्यादि श्रुतिबाधितं च नाभिन्नत्वं नाम तत्र भेदोऽपि सत्यः अभेदोऽपि सत्यः इति जैनसिद्धान्तः त्रिदण्डिनां च सिद्धान्तः वर्तते इति दृष्टमासीत्। एकमेव अद्वितीयं ब्रह्म इति ब्रह्मणः सत्यत्वम् एकस्य एव सत्यत्वम् उक्तमस्ति। नेह नानास्ति किञ्चन इत्यनेन अन्यस्य सर्वस्यापि असत्यम् असत्यता मुषात्मता उक्ता अस्ति तर्हि भेदोऽपि सत्यः अभेदोऽपि सत्यः इति उभयोः सत्यत्वं वक्तुं न शक्यते तत् श्रुतिबाधितम् इत्याशयः। अपि च क्षणिकत्वम् इति यत् सर्वं तत्र बौद्धैरुच्यते तच्च आकाशवत् सर्वगतश्च नित्यः इति तस्य नित्यत्वादि श्रुतिबाधितं तत् नित्यत्वादि प्रतिपादिका या श्रुतिः वर्तते तद्बाधितम् इदं वर्तते इति अत्र सर्वेषां पूर्वतनां पङ्क्तिं पठित्वा अग्रे गच्छामि। क्षणिकत्वं च आकाशवत् सर्वगतश्च नित्यः इत्यादि श्रुतिबाधितम् अत्र सर्वेषां मतस्य असत्वे प्रतिज्ञाते विशुद्धात्मकत्वात् इति हेतुः उच्यते। नाम विशिष्टज्ञानात् तत्र पङ्क्तिः का अस्ति श्लोके इति चेत् विशिष्टानुभूत्या विशुद्धात्मकत्वात् इति यतः अयं विशुद्धात्मकः वर्तते निर्विकल्पक अद्वितीय चैतन्य रूपः वर्तते अतः एते सर्वेपि सिद्धान्ताः अयुक्ताः इति आशयः। निर्विकल्पक अद्वितीय चैतन्य रूपत्वात् अस्य इमे सर्वेपि असमीचीनाः सिद्धान्ताः। तत्र किं कारणम् इति चेत् विशिष्टानुभूत्या विशिष्टा अनुभूतिः नाम सामान्या अनुभूतिः सविकल्पकानुभूतिः
तद् व्यावृत्ता विशिष्टा अनुभूतिः तत्त्वमस्यादि वाक्यजन्या अखण्डानुभूतिः निर्विकल्पक अद्वितीय चैतन्य रूपत्वं चैतन्य बुद्धिः सा बुद्धिः वर्तते इति कृत्वा तादृशः एव निर्विकल्पकः अद्वितीयः आत्मा शिवः केवलः अहमस्मि इति एवं सर्वव्यापकत्वम् अद्वितीयत्वं परमानन्दरूपत्वं च आत्मनः वर्तते तादृशः एव अहमस्मि इति अत्र श्लोकार्थः सिद्धः भवति। तत् अत्र सर्वेषां मतस्य असत्त्वे प्रतिज्ञाते विशुद्धात्मकत्वादिति हेतुः निर्विकल्पकत्वात् निर्विकल्पक अद्वितीय चैतन्य रूपत्वात् इत्यर्थः। अत्र हेतुः विशिष्टानुभूत्या इति कं प्रति हेतुः विशुद्धात्मकत्वात् इत्यत्र हेतुः अयं विशिष्टानुभूत्या विशुद्धात्मकत्वं सिद्ध्यति। विशिष्टा सविकल्पकानुभूति विशिष्टाः इत्यस्य अर्थः कः इत्युच्यते विशिष्टाः सविकल्पकानुभूतिभ्यः व्यावृत्ताः विशिष्टाः नाम सविकल्पकानुभूतिभ्यः व्यावृत्ताः याः तत्त्वमस्यादि वाक्यजन्याः अखण्डानुभूतिः जन्या या अखण्डानुभूतिः तया इत्यर्थः तया तस्य विशुद्धात्मकत्वं सिद्धमस्ति। तादृशः विशुद्धात्मकः शिवः केवलः अहमस्मि इति तेन सर्वव्यापकत्वम् अद्वितीय सर्वव्यापकं क्षन्तव्यः सर्वव्यापकत्वम् इति न सर्वव्यापकम् अद्वितीयं परमानन्दबोधरूपं च ब्रह्म इति सिद्धं भवति इति एतावत्पर्यन्तं तत्पदस्य वाच्यार्थः कः लक्ष्यार्थश्च कः इति निरूपितम्। इतोऽग्रे पुनः तद्विषये एव विचारः क्रियते इति चतुर्थः अपि श्लोकः समाप्तः अस्ति। मङ्गलं करोमि। श्री शंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणारसानां बोधाय विद्वे कमपि प्रबद्धम्। समयः कश्चित् अधिकः जातः रक्षन्तव्योः। समयाभावात् प्रश्नान् अतिरिक्तसमये ग्रूप् मध्ये प्रेषयितुं शक्यन्ते। एतावत्पर्यन्तं दिनत्रयं यावत् सरलतया सरसतया च द्वितीय तृतीय चतुर्थ श्लोकान् एवं प्रथमश्लोके च अवशिष्टभागं च पाठितवन्तः सन्ति आदित्याचार्याः। एतेभ्यः वेदविज्ञानशोधसंस्थानपक्षतः गुरुकुलपक्षतश्च हार्दाः धन्यवादाः। एवं अग्रिमकक्ष्या पुनः मंगलवासरे आरप्स्यते। तत्र सचिनाचार्याः अग्रिमभागं पाठयितुं वर्तन्ते। समापयामः। एवम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादाः।